ॐ श्रीगणेशाय नमः। ॐ सूर्योर्यमा भगस्पष्टा पूषारकः सविता रविः गभस्तिमानजः कालो मृत्युधर्ता प्रभाकरः दिव्या पश्य तेजस्या खं परायणम् सोमो बृहस्पतिः शुक्लो बुधुङ्गारकैव च इन्द्रो विवस्वान् दीप्तांशु शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः वेद्युतो जठराग्निरेन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं तत्र द्वापरश्च कलिः सर्वमलास्त्रयः कलाकाष्ठमुहूर्ताश्च क्षपायामस्तयाक्षणः संवत्सरको स्वतः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणसागरोऽसुश्च जीमूर्तो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः सृष्टा संवर्तको वह्नि सर्वलोकनमस्कृतः अनंत कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धनवन्तरिर्धूम्रकेतुरादिदेवो आदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चरात्मा सूक्ष्मात्मा मैत्रेया करुणान्वितः एतद्वे कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयं भुवा।